संकटनाशन गणेश स्तोत्रम्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तवासं स्मरे नित्यमायुष्कमार्धसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशशैतानि नामानि त्रिसन्ध्यं पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपति स्तोत्रं षड्भिरामस्यै फलं लभेत् संवत्सरेण सिद्ध्यं च लभेत् नात्र संशयः अष्टोभ्य ब्राह्मणेभ्यश्च लिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वं गणेशस्य प्रसादतः इति श्रीनारदपुराणे संकटनाशनं नाम गणेशस्तोत्रं सम्पूर्णम्।